सन्तपुत्राः सुहृदहुत वा सत्कलत्रं सुगेहं वित्ताधीशप्रतिमवसुमान् मो भवितु प्रकामम् आशास्वास्ताममृतकिरण स्पर्धिकीर्तिच्चटावा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः वादे सर्वानपि विजयतां सत्सभायौ नृपाग्रे भोगान् सर्वान् अनुभवतु वा दैवतैरप्यलभ्यान् भूमौ नीरे वियति चरितुं वर्ततां योगशक्तिः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः रूपं वास्तां कुसुमविशिखा खर्वगर्वापहारी शौर्यं वास्ताममरपति संक्षोभदक्षं नितान्तम् पृथ्वीपालप्रवरमकुटा घट्टनौ स्यात्पदेवा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः गेहे सन्तु प्रवरिभिषजः सर्वरोगापनोदाः देशे देशे बहुधनयुता बन्धवः सन्तु कामम् सर्वे लोकापि वचनतो दासवत्कर्म कुर्युः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः अध्यस्तां वा सुमणिखचितं दिव्यपारीणपीठं हस्त्वस्याद्यैरपि परिवृतो द्वारदेशोऽस्तु कामम् भूष्यन्तं वा भरणनिवहैरङ्गकान्यर्घशून्यैः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः दत्तामूर्ध्नि प्रवरमणिभिर्जुष्टदिव्यत्किरीटं वस्तां देहं विविधवसनैर्हेमसूत्रावबद्धैः आरुह्यासौ विचरतु भुवं तिर्यगान्दोलिकां वा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः सर्वाशान्तप्रकटितर वैर्वन्दिभिः स्तूयतां वा भेरीढक्का प्रमुखभिरुदं दिक्षु द्वन्द्वन्द्यतां वा पृथ्वीं सर्वामवतु रिपुभिः क्रान्तपादाग्रपीठः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः हृद्यां पद्यावलिमपि करोत्वर्धचित्रं सुकाव्यं षट्शास्त्रेष्वप्यमितधिषणग्रन्थसन्दोहकर्ता सर्वेषां स्यादमित हृदयानन्ददो वाङ्मुखैर्वा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः सन्तपुत्राः सुहृदहुत वा सत्कलत्रं सुगेहं वित्ताधीशप्रतिमवसुमान् मो भवितु प्रकामम् आशास्वास्ताममृतकिरण स्पर्धिकीर्तिच्चटावा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः वादे सर्वानपि विजयतां
सत्सभायौ नृपाग्रे भोगान् सर्वान् अनुभवतु वा दैवतैरप्यलभ्यान् भूमौ नीरे वियति चरितुं वर्ततां योगशक्तिः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः रूपं वास्तां कुसुमविशिखा खर्वगर्वापहारी शौर्यं वास्तामरपति संक्षोभदक्षं नितान्तम् पृथ्वीपालप्रवरमकुटा घट्टनौ स्यात्पदेवा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः गेहे सन्तु प्रवरिभिषजः सर्वरोगापनोदाः देशे देशे बहुधनयुता बन्धवः सन्तु कामम् सर्वे लोकापि वचनतो दासवत्कर्म कुर्युः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः अध्यस्तां वा सुमणिखचितं दिव्यपारीणपीठं हस्त्वस्याद्यैरपि परिवृतो द्वारदेशोऽस्तु कामम् भूष्यन्तं वा भरणनिवहैरङ्गकान्यर्घशून्यैः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः दत्तामूर्ध्नि प्रवरमणिभिर्जुष्टदिव्यत्किरीटं वस्तां देहं विविधवसनैर्हेमसूत्रावबद्धैः आरुह्यासौ विचरतु भुवं तिर्यगान्दोलिकां वा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः सर्वाशान्तप्रकटितर वैर्वन्दिभिः स्तूयतां वा भेरीढक्का प्रमुखभिरुदं दिक्षु द्वन्द्वन्द्यतां वा पृथ्वीं सर्वामवतु रिपुभिः क्रान्तपादाग्रपीठः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः हृद्यां पद्यावलिमपि करोत्वर्धचित्रं सुकाव्यं षट्शास्त्रेष्वप्यमितधिषणग्रन्थसन्दोहकर्ता सर्वेषां स्यादमित हृदयानन्ददो वाङ्मुखैर्वा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः सन्तपुत्राः सुहृदहुत वा सत्कलत्रं सुगेहं वित्ताधीशप्रतिमवसुमान् मो भवितु प्रकामम् आशास्वास्ताममृतकिरण स्पर्धिकीर्तिच्चटावा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः वादे सर्वानपि विजयतां सत्सभायौ नृपाग्रे भोगान् सर्वान् अनुभवतु वा दैवतैरप्यलभ्यान् भूमौ नीरे वियति चरितुं वर्ततां योगशक्तिः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः
रूपं वास्तां कुसुमविशिखा खर्वगर्वापहारी शौर्यं वास्तामरपति संक्षोभदक्षं नितान्तम् पृथ्वीपालप्रवरमकुटा घट्टनं स्यात्पदेवा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः गेहे सन्तु प्रवरिभिषजः सर्वरोगापनोदाः देशे देशे बहुधनयुता बन्धवः सन्तु कामम् सर्वे लोकापि वचनतो दासवत्कर्म कुर्युः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः अध्यस्तां वा सुमणिखचितं दिव्यपारीणपीठं हस्त्वस्याद्यैरपि परिवृतो द्वारदेशोऽस्तु कामम् भूष्यन्तं वा भरणनिवहैरङ्गकान्यर्घशून्यैः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः दत्तामूर्ध्नि प्रवरमणिभिर्जुष्टदिव्यत्किरीटं वस्तां देहं विविधवसनैर्हेमसूत्रावबद्धैः आरुह्यासौ विचरतु भुवं तिर्यगान्दोलिकां वा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः सर्वाशान्तप्रकटितर वैर्वन्दिभिः स्तूयतां वा भेरीढक्का प्रमुखभिरुदं दिक्षु द्वन्द्वन्द्यतां वा पृथ्वीं सर्वामवतु रिपुभिः क्रान्तपादाग्रपीठः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः हृद्यां पद्यावलिमपि करोत्वर्धचित्रं सुकाव्यं षट्शास्त्रेष्वप्यमितधिषणग्रन्थसन्दोहकर्ता सर्वेषां स्यादमित हृदयानन्ददो वाङ्मुखैर्वा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः सन्तपुत्राः सुहृदहुत वा सत्कलत्रं सुगेहं वित्ताधीशप्रतिमवसुमान् मो भवितु प्रकामम् आशास्वास्ताममृतकिरण स्पर्धिकीर्तिच्चटावा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः वादे सर्वानपि विजयतां सत्सभायौ नृपाग्रे भोगान् सर्वान् अनुभवतु वा दैवतैरप्यलभ्यान् भूमौ नीरे वियति चरितुं वर्ततां योगशक्तिः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः रूपं वास्तां कुसुमविशिखा खर्वगर्वापहारी शौर्यं वास्तामरपति संक्षोभदक्षं नितान्तम् पृथ्वीपालप्रवरमकुटा घट्टनं स्यात्पदेवा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः गेहे सन्तु प्रवरिभिषजः
सर्वरोगापनोदाः देशे देशे बहुधनयुता बन्धवः सन्तु कामम् सर्वे लोकापि वचनतो दासवत्कर्म कुर्युः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः अध्यस्तां वा सुमणिखचितं दिव्यपारीणपीठं हस्त्वस्याद्यैरपि परिवृतो द्वारदेशोऽस्तु कामम् भूष्यन्तं वा भरणनिवहैरङ्गकान्यर्घशून्यैः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः दत्तामूर्ध्नि प्रवरमणिभिर्जुष्टदिव्यत्किरीटं वस्तां देहं विविधवसनैर्हेमसूत्रावबद्धैः आरुह्यासौ विचरतु भुवं तिर्यगान्दोलिकां वा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः सर्वाशान्तप्रकटितर वैर्वन्दिभिः स्तूयतां वा भेरीढक्का प्रमुखभिरुदं दिक्षु द्वन्द्वन्द्यतां वा पृथ्वीं सर्वामवतु रिपुभिः क्रान्तपादाग्रपीठः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः हृद्यां पद्यावलिमपि करोत्वर्धचित्रं सुकाव्यं षट्शास्त्रेष्वप्यमितधिषणग्रन्थसन्दोहकर्ता सर्वेषां स्यादमित हृदयानन्ददो वाङ्मुखैर्वा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः सन्तपुत्राः सुहृदहुत वा सत्कलत्रं सुगेहं वित्ताधीशप्रतिमवसुमान् मो भवितु प्रकामम् आशास्वास्ताममृतकिरण स्पर्धिकीर्तिच्चटावा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः वादे सर्वानपि विजयतां सत्सभायं नृपाग्रे भोगान् सर्वान् अनुभवतु वा दैवतैरप्यलभ्यान् भूमौ नीरे वियति चरितुं वर्ततां योगशक्तिः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः रूपं वास्तां कुसुमविशिखा खर्वगर्वापहारी शौर्यं वास्ताममरपतिसंक्षोभदक्षं नितान्तम् पृथ्वीपालप्रवरमकुटा घट्टनं स्यात्पदेवा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः गेहे सन्तु प्रवरिभिषजः सर्वरोगापनोदाः देशे देशे बहुधनयुता बन्धवः सन्तु कामम् सर्वे लोकापि वचनतो दासवत्कर्म कुर्युः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः अध्यस्तां वा सुमणिखचितं दिव्यपारीणपीठं
हस्त्वस्याद्यैरपि परिवृतो द्वारदेशोऽस्तु कामम् भूष्यन्तं वा भरणनिवहैरङ्गकान्यर्घशून्यैः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः दत्तामूर्ध्नि प्रवरमणिभिर्जुष्टदिव्यत्किरीटं वस्तां देहं विविधवसनैर्हेमसूत्रावबद्धैः आरुह्यासौ विचरतु भुवं तिर्यगान्दोलिकां वा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः सर्वाशान्तप्रकटितर वैर्वन्दिभिः स्तूयतां वा भेरीढक्का प्रमुखभिरुदं दिक्षु द्वन्द्वन्द्यतां वा पृथ्वीं सर्वामवतु रिपुभिः क्रान्तपादाग्रपीठः सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः हृद्यां पद्यावलिमपि करोत्वर्धचित्रं सुकाव्यं षट्शास्त्रेष्वप्यमितधिषणग्रन्थसन्दोहकर्ता सर्वेषां स्यादमित हृदयानन्ददो वाङ्मुखैर्वा सर्वं व्यर्थं मरणसमये साम्ब एकः सहायः इति साम्बाष्टकं सम्पूर्णम्।